ब्रह्मवैवर्तपुराणान्तर्गतम्। ॐ नमो महादेवाय। कवचम्। बाणासुर उवाच महेश्वर महाभागकवचं यत्प्रकाशितं संसारपावनं नाम कृपया कथय प्रभो। महेश्वर उवाच शृणु वक्ष्यामि हे वत्स कवचं परमाद्भुतम्। अहं तुभ्यं प्रदास्यामि गोपनीयं सुदुर्लभम्। पुरा दुर्वाससे दत्तं त्रैलोक्यविजयाय च ममैवेदं च कवचं भक्त्या यो धारयेत् सुधीः। जेतुं शक्नोति त्रैलोक्यं भगवन्नवलीलया। संसारपावनस्यास्य कवचस्य प्रजापतिः। ऋषिश्छन्दश्च गायत्री देवोऽहं च महेश्वरः। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। पञ्चलक्षजपेनैव सिद्धिदं कवचं भवेत्। यो भवेत् सिद्धिकवचो मम तुल्यो भवेत् भुवि। तेजसा सिद्धियोगेन तपसा विक्रमेण च। शम्भुर्मे मस्तकं पातु मुखं पातु महेश्वरः। दन्तपङ्कितं नीलकण्ठोऽप्यद्धरोष्ठं हरस्वयम्। कण्ठं पातु चन्द्रचूड स्कन्धो वृषभवाहनः। वक्षस्थलं नीलकण्ठः पातु पृष्ठं दिगम्बरः। सर्वाङ्गं पातु विश्वेश सर्वदिक्षु च सर्वदा। स्वप्ने जागरणे चैव स्थाणुर्मे पातु सन्ततम्। इति ते कथितं बाणकवचं परमाद्भुतम्। यस्मै कस्मै न दातव्यं गोपनीयं प्रयत्नतः। यत्फलं सर्वतीर्थानां स्नानेन लभते नरः। तत्फलं लभते नूनं कवचस्यैव धारणात्। इदं कवचमज्ञात्वा भजेन्मां यः सुमन्दधीः। शतलक्षप्रजप्तोऽपि न मन्त्रसिद्धिदायकः। सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजकल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। तव राजः। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं। योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं। तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं। वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तीनां नरकार्णवतारणम्। आशुतोषं प्रसन्नास्यं करुणामयसागरं। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं। ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं। विषयाणां विभेदेन बिभ्रतं बहुरूपकं। जलरूपम् अग्निरूपम् आकाशरूपम् ईश्वरं। वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्। आत्मनस्वपदं दातुं समर्थमवलीलया। भक्तजीवनमीशं च भक्तानुग्रहकारकं। वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम्। अपरिच्छिन्नमीशान महोवाङ्मनसोपरं। व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं। त्रिशूलपट्टिशधरं सस्मितं चन्द्रशेखरम्। इत्युक्त्वास्तव राजेन नित्यं बाणः सुसंयतः। प्राणमच्छन्करं भक्त्या दुर्वासाश्च मुनीश्वरः।
इदं दत्तं वसिष्ठेन गन्धर्वाय पुरामुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः सम्यतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवं भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा सम्यतश्च लभेद्भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेक मास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगा शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिमं द्विजः तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचिद्बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्या सुविनीतां सतीं वरां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखी दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् इति श्रीब्रह्मवैवर्ते महापुराणे ब्रह्मखण्डे सौतिशौनकसंवादे शङ्करस्तोत्रकथनं नाम 19ोऽध्यायः। ब्रह्मवैवर्तपुराणान्तर्गतम् ॐ नमो महादेवाय। कवचं बाणासुर उवाच महेश्वर महाभागकवचं यत्प्रकाशितं संसारपावनं नाम कृपया कथय प्रभो। महेश्वर उवाच शृणु वक्ष्यामि हे वत्स कवचं परमाद्भुतम् अहं तुभ्यं प्रदास्यामि गोपनीयं सुदुर्लभम् पुरा दुर्वाससे दत्तं त्रैलोक्यविजयाय च ममैवेदं च कवचं भक्त्या यो धारयेत् सुधीः जेतुं शक्नोति त्रैलोक्यं भगवन्नवलीलया संसारपावनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवोऽहं च महेश्वरः धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः पञ्चलक्षजपेनैव सिद्धिदं कवचं भवेत् यो भवेत् सिद्धिकवचो मम तुल्यो भवेद् भुवि तेजसा सिद्धियोगेन तपसा विक्रमेण च शम्भुर्मे मस्तकं पातु मुखं पातु महेश्वरः दन्तपङ्कितं नीलकण्ठोऽप्यद्धरोष्ठं हरस्वयं कण्ठं पातु चन्द्रचूड स्कन्धो वृषभवाहनः वक्षस्थलं नीलकण्ठः पातु पृष्ठं दिगम्बरः सर्वाङ्गं पातु विश्वेश सर्वदिक्षु च सर्वदा स्वप्ने जागरणे चैव
स्थाणुर्मे पातु सन्ततम् इति ते कथितं बाणकवचं परमाद्भुतं यस्मै कस्मै न दातव्यं गोपनीयं प्रयत्नतः यत्फलं सर्वतीर्थानां स्नानेन लभते नरः तत्फलं लभते नूनं कवचस्यैव धारणात् इदं कवचमज्ञात्वा भजेन्मां यः सुमन्दधीः शतलक्षप्रजप्तोऽपि न मन्त्रसिद्धिदायकः सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजकल्पतरुर्वसिष्ठो दत्तवान् पुरा ॐ नमः शिवाय तव राजः बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रतं बहुरूपकं जलरूपम् अग्निरूपम् आकाशरूपम् ईश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनस्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसोपरं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिशधरं सस्मितं चन्द्रशेखरम् इत्युक्त्वास्तव राजेन नित्यं बाणः सुसंयतः प्राणमच्छन्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरामुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवं भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनोधनं यक्ष्मग्रस्तो वर्षमेक मास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगा शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिमं द्विजः तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचिद्बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्या सुविनीतां सतीं वरां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखी दरिद्रश्च
मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् इति श्रीब्रह्मवैवर्ते महापुराणे ब्रह्मखण्डे सौतिशौनकसंवादे शङ्करस्तोत्रकथनं नाम 19.